श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। इदानीम् अधिकरणमस्ति आकाशाधिकरणं। तत्र सिद्धान्तसूत्रमस्ति, अतः एकसूत्रात्मकम् इदम् अधिकरणमस्ति। प्रथममेव तत्र सूत्रमस्ति आकाशस्तल्लिङ्गा इति सूत्रम्। आकाशः तल्लिङ्गा। छान्दोग्ये आकाशपदवाच्यः परमात्मा एव अस्ति। कुतः? तल्लिङ्गा। तस्य लिङ्गं तल्लिङ्गं, तस्मात् तल्लिङ्गात् नाम ब्रह्मलिङ्गा इति। इदानीम् अधिकरणस्य विषये छान्दोग्योपनिषदि कथं तत् प्रकरणमस्ति तद् अस्माभिः गतवर्गे दृष्टम्। अतः साक्षात् अत्र भाष्यकारः वदन्ति इदम् आमनन्ति, नाम ये छन्दोगाः सन्ति ते एवम् आमनन्ति, एवं वदन्ति अस्य लोकस्य का गतिः। इदानीम् एषः कः वदति? शालावत्यः। सः पृच्छति, जैवलीं राजानं पृच्छति। यः शालावत्यब्राह्मणः वर्तते सः जैवलीं राजानं पृच्छति अस्य लोकस्य का गतिः। तदा जैवलिः किं वदति? आकाश इति होवाच। अस्य नाम अस्य पृथ्वीलोकस्य अपि च अन्यलोकस्य कः आधारः? तदा राजा एवं ब्रूते आकाश इति होवाच। आकाश इति ह इति सः उवाच। अनन्तरं सः अग्रे वदति सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्त आकाशं प्रत्यस्तं यन्त्याकाशो ह्येवेभ्यो जायान् आकाशः परायणम्। एवं सः वदति। सर्वाणि इमानि भूतानि आकाशाद् एव समुत्पद्यन्ते इत्युक्ते अयम् अस्य पृथ्वीलोकस्य आधारभूतः अयं यः आकाशः अस्ति, तस्माद् आकाशात् सर्वाणि भूतानि समुत्पद्यन्ते इत्युक्ते अयम् आकाशः सर्वेषां भूतानां कारणम् अस्ति। आकाशं प्रत्यस्तं यन्ति, प्रलयकाले एतानि सर्वाणि भूतानि आकाशं प्रति अस्तं यन्ति, आकाशे एव लीनानि भवन्ति। अनन्तरम् आकाशः कीदृशः वर्तते? एतेभ्यः भूतेभ्यः तदा उच्यते आकाशो ह्येवेभ्यः, आकाशो हि एव एभ्यः ज्यायान्, एतेभ्यः सर्वेभ्यः भूतेभ्यः आकाशः ज्यायान् वर्तते, बृहद् वर्तते। अनन्तरम् आकाशः परायणम्। आकाशः परायणं, परायणं नाम आधारः, प्रतिष्ठा। आकाशः सर्वेषाम् आधारः अस्ति, न केवलम् अस्य लोकस्य अपि तु अन्येषामपि भूतानाम् आकाशः आधारः अस्ति इति तत्र वाक्यमस्ति। तत्र संशयः कः? किम् आकाशशब्देन परं ब्रह्म अभिधीयत उत भूताकाशमिति इति संशयः वर्तते न, कि आकाशशब्देन अत्र परं ब्रह्म अभिधीयते अथवा भूताकाशमिति। संशयस्य कारणं किम् अस्ति? यतोहि सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते, तर्हि सर्वेषां भूतानाम् उत्पत्तिः इति लिङ्गं ब्रह्मणः वर्तते। अतः आकाश ब्रह्मपि भवितुमर्हति। अपि च आकाशशब्दस्य प्रयोगः लोके भूताकाशे रूढः वर्तते। आकाशशब्दः भूताकाशे रूढः वर्तते। अतः रूढित्वात् भूताकाशस्यापि ग्रहणं भवितुमर्हति। भूताकाशे एव सर्वादौ बुद्धिपथम् आरोहति। अतः संशयः वर्तते कि अत्र कतरस्य ग्रहणं करणीयम् आकाशशब्देन, तदेव उच्यते न। कुतः संशयः? उभयत्र प्रयोगदर्शनात्। आकाशशब्दस्य उभयत्रापि प्रयोगः वर्तते, इत्युक्ते ब्रह्मणि अपि प्रयोगः वर्तते न। तत्र अस्ति खलु यदेष आकाशः आनन्दो न स्यात् इति तैत्तिरीयोपनिषदि वर्तते। यदेष आकाशः आनन्दो न स्यात् इति तैत्तिरीयोपनिषदि गते अधिकरणे एव पठितमस्ति। तत्र आकाशपदं ब्रह्मवाचकमस्ति। अतः ब्रह्मणि अपि आकाशशब्दस्य प्रयोगः वर्तते।
है न यदेष आकाश इति आनन्दत्वस्य असाधारणस्य श्रवणात् आकाशः ब्रह्म इति तत्र नाम गते एव अधिकरणे अवधारितमस्ति। तर्हि गते एव अधिकरणे आकाशशब्दः ब्रह्मवाचकः इति यदा निश्चितः तदा अत्रापि आकाशशब्देन ब्रह्मेव गृह्यताम् एवं। तर्हि पुनः विचारस्य प्रसङ्गः नास्ति। किन्तु अत्र उच्यते उभयत्र प्रयोगदर्शनात् लोके अयं शब्दः भूताकाशे रूढः वर्तते। अतः भूतविशेषे तावत् सुप्रसिद्धो लोकवेदयोः आकाशशब्दः न भूतविशेषे अयं यः आकाश इति शब्दः वर्तते सः शब्दस्तु सुप्रसिद्धः एव अस्ति। कुत्र? लोके वेदे च। लोकेऽपि आकाशशब्देन भूताकाशस्य ग्रहणं भवति, एवमेव वेदे अपि आकाशशब्देन भूताकाशस्य ग्रहणं भवति। अतः एवं रूपेण भूतविशेषे तु युज्यते न इत्युक्ते आधिक्येन तस्य प्रयोगः वर्तते। ब्रह्मणि तु आकाशशब्दस्य क्वचिदेव प्रयोगः भवति। तदुच्यते ब्रह्मण्यपि क्वचित् प्रयुज्यमानो दृश्यते, सर्वत्र न। यथा यदेष आकाश आनन्दो न स्यात् तत्र ब्रह्मणि अपि आकाशशब्दस्य प्रयोगः वर्तते। इदानीम् उच्यते यत्र वाक्यशेषवशाद् असाधारणगुणश्रवणाद्वा निर्धारितं ब्रह्म भवति। इत्युक्ते ब्रह्मणि यत्र आकाशशब्दस्य प्रयोगः कृतः वर्तते तत्र कथम् अस्माभिः निर्धार्यते यद् अत्र आकाशशब्दः ब्रह्मवाचकः? तदुच्यते वाक्यशेषवशात्। वाक्यशेषवशात् है न। यथा यदेष आकाशः आनन्दो न स्यात् तर्हि अनन्तरम् आकाशो वै नाम नामरूपयोर्निर्वहिता अनन्तरम् अन्ते गत्वा तद् ब्रह्म इत्युक्ते तद् आकाशः ब्रह्म इति स्वयं श्रुतिः वदति। इत्युक्ते वाक्यशेषवशात् अपि च असाधारणगुणश्रवणाद् वा अथवा तस्य आकाशस्य यदि कश्चित् असाधारणः गुणः श्रूयते, यथा एषः आकाशः सर्वेषां भूतानां कारणमस्ति, तर्हि सर्वेषां भूतानां कारणत्वम् इति कश्चित् असाधारणः गुणः वर्तते। स च असाधारणः गुणः ब्रह्मणि भवितुमर्हति। अतः आकाशशब्दः ब्रह्मणि प्रयुज्यते इति। यथा तदेव उदाहरणं दीयते, एतरीय उदाहरणं यदेष आकाशः आनन्दो न स्यात् इति। एतद् अनन्तरं छान्दोग्येऽपि तत्र आकाशशब्दः तैत्तिरीय आकाशशब्दः ब्रह्मवाचकः वर्तते। यद् एषः आकाशः आनन्दो न स्यात् आनन्दस्वरूपः एषः आकाशः न स्यात् तर्हि आनन्दस्वरूपस्तु केवलं ब्रह्मेव वर्तते। भूताकाशः आनन्दस्वरूपः नास्ति। अतः अत्र आकाशशब्दः ब्रह्मवाचकः वर्तते। किमपि पृच्छति? यदि एष आकाशः आनन्दो न स्यात् तर्हि ब्रह्मणि कथं? न न न अत्र पश्यतु यद् एषः आकाशः है न कीदृशः आकाशः? आनन्दः। आनन्द इति तस्यैव विशेषणं। यदि एषः आकाशः आनन्दः न स्यात् इत्युक्ते एषः आनन्दः आकाशः न स्यात्। आनन्द इत्युक्ते एषः आनन्दात्मकः आकाशः यदि न स्यात् तर्हि किमपि न स्यात्। एवं तत्र श्रुतो वर्तते। तर्हि तत्र एषः यः आकाशशब्दः वर्तते आनन्दात्मकः अत्र आकाशः, सः आकाशः कः? भूताकाशः नास्ति। न सः आकाशः भूताकाशः नास्ति। अत्र आकाशशब्दः ब्रह्मवाचकः वर्तते। एवमेव छान्दोग्येऽपि पश्यामः इति। आकाशो वै नाम न तस्य नाम अस्ति आकाशः। आकाशो वै नाम तस्य आकाश इति नाम वर्तते। अनन्तरं नामरूपयोर्निर्वहिता। अनन्तरं सः आकाशः कीदृशः वर्तते? सः निर्वहिता वर्तते। सः निर्वहिता धारणकर्ता वर्तते। कयोः? नामरूपयोः। नाम तथा च रूपं तयोः नामरूपयोः सः निर्वहिता वर्तते सः आकाशः। अनन्तरं ते नाम प्रथमाद्विवचनं ते नामरूपे यदन्तरा है न यदन्तरा यस्य अन्तः अस्ति यस्य अन्तः स्तः ते नाम
यस्य अन्त इत्युक्ते सः आकाशः नामरूपयोः अपि आधारः वर्तते। तर्हि सः आकाशः कः? तर्हि वाक्यशेषे एव सूयते तद् ब्रह्म। तर्हि एतद् वाक्यशेषः वर्तते तद् ब्रह्म। तर्हि तद् ब्रह्म इति वाक्यशेषवशात् अस्माभिः अत्र आकाशो वै नाम सः आकाशः ब्रह्म अस्ति इति वाक्यशेषवशात् निर्धार्यते। अनन्तरं यदेष आकाशः आनन्दो न स्यात् इत्यत्र तु वाक्यशेषः नास्ति, इत्यत्र तु असाधारणगुणः वर्तते। आनन्दः इति असाधारणगुणः अस्ति। तर्हि आनन्दरूप असाधारणगुणश्रवणात् अत्र आकाशशब्दः ब्रह्मवाचकः इति निर्धार्यते। इत्युक्ते एवं रूपेण संशयः भवति इति चैवमादौ अतः संशयः एवं जी। तर्हि इदानीं पृच्छ्यते किं पुनरत्र युक्तं? तदा पूर्वपक्षी कृते पृच्छामः, तर्हि अत्र किं युक्तं? सः वदति भूताकाशम् इति। आकाशशब्देन भूताकाशस्य ग्रहणं युक्तम् अस्ति। उतः तस्य का युक्तिः? सदुच्यते तद्धि प्रसिद्धतरेण प्रयोगेण शीघ्रं बुद्धिमारोहसि। भूताकाशे आकाशशब्दस्य प्रयोगः प्रसिद्धतरः वर्तते। प्रसिद्धतमः इति नास्ति, यतोहि आकाशशब्दस्य प्रयोगः क्वचित् ब्रह्मणि अपि अस्ति, अतः प्रसिद्धतमः इति नास्ति, प्रसिद्धतरः वर्तते। अतः तद्धि प्रसिद्धतरेण प्रयोगेण शीघ्रं बुद्धिमारोहति। अतः आकाश इति श्रवणमात्रेण एव भूताकाश एव अस्माकं बुद्धिमारोहति। एवं किल? भूताकाश एव बुद्धौ उपस्थितः भवति। अनन्तरं पूर्वपक्षिणः अत्र युक्तिः वर्तते, तदुच्चारयामः। स एवं वदति न च अयम् आकाशशब्दः उभयोः साधारणः शक्यो विज्ञातुं। यद्यपि आकाशशब्देन क्वचिद् अथवा यद्यपि आकाशशब्दः क्वचिद् ब्रह्मणि प्रयुज्यमानो दृश्यते, तथापि अयम् आकाशशब्दः उभयसाधारणः इति वक्तुं न शक्यते, इति वक्तुम् उचितं नास्ति। उभयसाधारण इत्युक्ते कि आकाशशब्देन भूताकाशस्यापि ग्रहणं भवति, आकाशशब्देन ब्रह्मणः अपि ग्रहणं भवति मुख्यया वृत्त्या इति। एतत्तु अयं पक्षः युक्तः नास्ति। कुतः युक्तः नास्ति? तदा सः पूर्वपक्षी वदति अनेकार्थत्वप्रसङ्गात्। यदि एकस्य शब्दस्य अनेके अर्थाः भवन्ति तदानीम् अनेकार्थत्वप्रसङ्गः आगच्छति। अहं कदाचित् अनेके अर्थाः मुख्यया वृत्त्या अभिधया वृत्त्या यदि अनेके अर्थाः भवन्ति तदानीं यदि कश्चित् वक्ता श्रोतारमेवं वदति आकाशं पश्यतु, तदा अस्तु आकाशम् इत्युक्ते आकाशशब्दस्य प्रयोगः अर्थः ब्रह्मपि वर्तते। ब्रह्म कथं द्रष्टुं शक्यते? तत्तु अवाङ्मनसो गोचरम् अस्ति। एवम् अनेकार्थत्वप्रसङ्गः भवति। एवं किल? तस्माद् पूर्वपक्षी वदति कि आकाशशब्दस्य मुख्यः अर्थः एक एव अस्ति, सः अस्ति भूताकाशः। आकाशशब्देन यत्र ब्रह्म इति अर्थस्य प्राप्तिः भवति सा प्राप्तिः तु गौण्यावृत्त्या भवति, गौण्यावृत्त्या भवति, न तु मुख्यया वृत्त्या। तद् सः वदति तस्माद् ब्रह्मणि गौणः आकाशशब्दो भवितुम् अर्हति। अतः ब्रह्मणि गौणः एव आकाशशब्दः भवितुम् अर्हति, न मुख्यः। तर्हि प्रश्नः वर्तते ब्रह्मणि अपि गौण्यावृत्त्यापि आकाशशब्दस्य प्रयोगः किमर्थं कृतः वर्तते? ब्रह्म कीदृशं वर्तते? तर्हि आकाशवत् सर्वगतः इति श्रुतिः अस्ति। जलवत् सर्वगतः किमर्थं? जलवत् सर्वगतं ब्रह्म इति किमर्थं नोच्यते? पृथ्वीवत् सर्वगतं ब्रह्म इति किमर्थं नोच्यते? आकाशस्य एव किमर्थं ग्रहणं भवति? तदा पूर्वपक्षी वदति कि ब्रह्मणि आकाशे च कश्चिद् समानः धर्मः वर्तते। सः कः? वदति विभुत्वादिभिः बहुभिर्धर्मैः यथा आकाशः निर्वयवः ब्रह्मपि निर्वयवम्, आकाशः विभुः तद्वद् ब्रह्म अपि विभुः। एवं बहुभिः धर्मैः सदृशम् आकाशेन ब्रह्म भवति एव न च मुख्यसम्भवे। एवं रूपेण यदा आकाशशब्दस्य मुख्यः अर्थः सम्भवति
तदानीं गौणो अर्थो ग्रहणं न अर्हति। यदा मुख्यः अर्थः सम्भवति तदा गौणः अर्थः ग्रहीतुं न शक्यते। गौणार्थस्य ग्रहणं तु मुख्यार्थबाधे सत्येव भवति। मुख्यार्थबाधे लक्षणम् इति साहित्यिकाः वदन्ति। न सम्भवति च इह मुख्यस्य एव आकाशस्य ग्रहणम्। अत्र तु सर्वाणि अस्य लोकस्य का गतिः आकाश इति होवाच सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते इत्यत्र आकाशशब्दस्य मुख्यः अर्थः सम्भवति, मुख्यार्थस्य बाधः एव नास्ति। तर्हि मुख्यार्थस्य बाधः नास्ति तर्हि मुख्यार्थस्य परित्यागो न युक्तः। मुख्यार्थं परित्यज्य गौणार्थः ग्रहीतुं न शक्यते इति पूर्वपक्षी वदति। सम्भवति च इह मुख्यस्य आकाशस्य ग्रहणं। इदानीं सिद्धान्ति मध्ये एवं वदति ननु भूताकाशपरिग्रहे आकाशशब्देन भूताकाशस्य परिग्रहणं क्रियते तर्हि वाक्यशेषो नोपपद्यते। सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते इति वाक्यशेषः वर्तते। अयं वाक्यशेषः न उपपद्यते इति तदा पूर्वपक्षी वदति नैष दोषः, अयमपि दोषः नास्ति, समाधानं भवितुमर्हति। कथं? भूताकाशस्यापि वायव्यादिक्रमेण कारणत्वोपपत्तेः। अत्र किं वाक्यशेषे किम् उक्तमस्ति कि अयम् आकाशं सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते। तर्हि इदानीं यदि प्रक्रियां पश्यामः, वेदान्तस्य प्रक्रियां पश्यामः, तर्हि भूतानि कति सन्ति? 5 सन्ति। तर्हि आकाशः सर्वाणि इमानि भूतानि, सर्वाणि भूतानि इत्युक्ते वायुव्यादीनि भूतानि आकाशादेव समुत्पद्यन्ते इति पूर्वपक्षे वदति, योजयितुं शक्यते। अनन्तरं वायोः कारणम् आकाशः वर्तते। अनन्तरं वायोः सकाशात् कस्य उत्पत्तिः भवति? अपाम् उत्पत्तिः भवति। तर्हि अपां कारणं यद्यपि वायुः वर्तते किन्तु आकाशतन्मात्रसहितः यः वायुः वर्तते सः वायुः अपां कारणमस्ति। तर्हि भूताकाशः अपि परम्परया तु कारणम् अस्त्येव। अवगतं किल? जी। अतः सः वदति भूताकाशस्यापि वायुव्यादिक्रमेण कारणत्वोपपत्तेः। अनन्तरं विज्ञायते हि श्रुतिरपि भूताकाशस्य एवं कारणत्वं वदति। तस्माद्वा एतस्माद् आत्मनः आकाशः सम्भूतः, आकाशाद् वायुः, वायोः अग्निः। वायोः अग्निः इत्युक्ते आकाशसहित आकाशसहितात् वायोः अग्नेः उत्पत्तिः भवति। अस्तु, एतत् सर्वमपि पूर्वपक्षी वदति। अवगम्यते किल? जो पूर्व पक्षी अपना जो पक्ष है बड़ा दृढ़ कर रहा है, तो सिद्धांति को सारे पक्षों का खंडन करना होगा, निराकरण करना होगा। अनन्तरं वाक्यशेषे एतदपि अस्ति, आकाशो हि एव एभ्यः ज्यायान् आकाशः परायणम् इति वाक्यशेषे अस्ति किल? आकाशः ज्यायान् वर्तते, है न, बृहद् वर्तते, है न। कदा? पूर्वपक्षी वदति ज्यायस्त्व परायणत्वे अपि, है न, भूतान्तरापेक्षया उपपद्येते, है न। जायस्त्व परायणत्वे, जायस्त्वं नाम इतरभूतापेक्षया आकाशः ज्यायान् वर्तते। पृथ्वी, है न, ज्यायसी नास्ति, परिचिन्ना वर्तते। जलमपि परिचिन्नं वर्तते, तेजः अपि परिचिन्नं वर्तते, वायुरपि परिचिन्नः वर्तते, किन्तु एतेभ्यः भूतेभ्यः आकाशः विभुः वर्तते, है न। वायु विभुः नास्ति, न। सर्वेषु भूतेषु आकाशे एव विभुः वर्तते, अतः विभुत्वात् ज्यायान् वर्तते, एवम् उपपादयितुं शक्यते। अनन्तरं परायणम्, अनन्तरं पृथिव्याः कारणं जलमस्ति, है न। पृथ्वी सहित जलस्य कारणं तेजः, पृथ्वी जल सहित तेजसः कारणं वायुः। एवं रूपेण क्रमेण पश्यामः तर्हि आकाशः सर्वे पृथ्वी सहितात् पृथ्वी जल तेजो वायूनामपि कारणम् आकाशः वर्तते। अतः आकाशः परायणमपि अस्ति, तदपि उपपद्यते भूताकाशपक्षे। अतः स पूर्वपक्षो वदति तस्माद् आकाशशब्देन भूताकाशस्य ग्रहणं, आकाशशब्देन भूताकाशस्य ग्रहणम् इत्येवं प्राप्ते ब्रूमः। इदानीं पूर्वपक्ष एवं प्राप्यते, तदा अत्र ब्रूमः आकाशस्थलिङ्गात्। इदानीं सूत्रम् आयाति, आकाशशब्देन ब्रह्मणो ग्रहणं युक्तं,
कुतः तल्लिङ्गात् परस्य हि ब्रह्मणः इदं लिङ्गमस्ति इत्युक्ते किं लिङ्गं सर्वाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते इति परब्रह्मणः लिङ्गमस्ति परस्माद्हि ब्रह्मणः भूतानाम् उत्पत्तिः इति वेदान्तेषु मर्यादा वस्तुतः सर्वेषामपि भूतानाम् उत्पत्तिः परस्माद् ब्रह्मणः भवति इति मर्यादा इति नियमः वर्तते न तर्हि मध्यपूर्वपक्षी वदति ननु भूताकाशस्यापि वायव्यादिक्रमेण कारणत्वम् अस्माभिः दर्शितं किल तदा सिद्धान्ती वदति सत्यं दर्शितं किन्तु भूताकाशः सर्वेषामपि भूतानां मूलं कारणं नास्ति तस्य भूताकाशस्यापि अन्यत् कारणान्तरमस्ति एतद् अयं भूताकाशः मूलं कारणं नास्ति अतः तथापि मूलकारणस्य ब्रह्मणः अपरिग्रहाद् आकाशादेव इति अवधारणं न अत्र वाक्यशेषे किमस्ति सर्वाणि हवा इमानि भूतानि आकाशाद् एवकारस्य प्रयोगः वर्तते अवधारणार्थे तर्हि सर्वेषां भूतानां मूलकारणम् अयं भूताकाशः नास्ति मूलकारणं तु भूताकाशात् भिन्नं किञ्चिदस्ति अतः ब्रह्मणः अपरिग्रहाद् आकाशाद् एव इत्यवधारणं सर्वाणि च भूतविशेषणं न अनुकूलं स्यात् अपि च आकाशं प्रत्यस्तं यन्ति इत्यपि ब्रह्मलिङ्गम् अस्ति सर्वेषां भूतानाम् उत्पत्तिः नाम सर्वेषां भूतानां लयः ब्रह्मणि भवति इत्यपि ब्रह्मलिङ्गं वर्तते अनन्तरम् आकाशो ह्येवेभ्यो ज्यायान् आकाशः परायणम् इति च ज्यायस्त्वपरायणत्वे एतदपि ब्रह्मलिङ्गं वर्तते कथं तदुच्यते ज्यायस्त्वं हि अनापेक्षिकम् इत्युक्ते अत्र ज्यायस्त्वं बृहत्त्वम् एतद्यदि उक्तमस्ति तद् अनापेक्षिकमस्ति इत्युक्ते अन्यभूतानाम् अपेक्षया तद् ब्रह्म ज्यायान् वर्तते इति नास्ति तस्य यद् ज्यायस्त्वं वर्तते तद् अन्यभूतनिरपेक्षम् अस्ति यथा लोके अयं सुखी वर्तते अथवा आनन्दी वर्तते तर्हि एषः यः आनन्दः वर्तते सः आनन्दः सातिशयः वर्तते न सातिशयः अधिकः कस्यचित् अधिकः कस्यचित् किन्तु ब्रह्मणः यः आनन्दः वर्तते सः निरतिशय आनन्दः तद्वदेव ब्रह्मणः यत् ज्यायस्त्वं वर्तते तदपि निरतिशयं ज्यायस्त्वं वर्तते निरतिशयं परायणत्वं तस्य वर्तते तदपि परमात्मन्येव एकस्मिन् आम्नातं तद् चान्दोग्ये तत्र ज्यायान् पृथिव्या स परमात्मा कीदृशः ज्यायान् पृथिव्या ज्यायान् अन्तरिक्षात् ज्यायान् दिवः ज्यायान् एज्ञः लोकेभ्यः इति एवमेव तथा परायणस्त्वमपि परमकारणत्वात् परमात्मन्येव उपपन्नतरं परायणत्वमपि तदपि परमात्मनि एव उपपन्नतरम् आधारत्वमपि श्रुतिश्च भवति कथं विज्ञानमानन्दं ब्रह्म यद् विज्ञानम् आनन्दं यद् ब्रह्म वर्तते तद् रातेः धातु रातेः नाम धनस्य दाता स रातेः धातुः परायणं सर्वेषां परायणमस्ति तद् ब्रह्म इति अतः आकाशः वस्तुतः अत्र ब्रह्मेव एव अपि च इदानीम् अत्र उच्यते अपि च अंतवत्वदोषेण पहले तो उसने दालभ्य ने शालावत्य को पूछा था और फिर शालावत्य ने दालध्य के पक्ष का खंडन कर दिया फिर दालध्य ने शालावत्य को पूछा तो शालावत्य ने फिर अपना पक्ष बताया तो उसका खंडन किसने किया जयवली ने किया था कि तुम्हारा ये जो आधार है ये तो अंतवान है ना ये तो अंतवान वाला है अनित्य है अतो उच्यते अपि च अंतवत्वदोषेण शालावत्यस्य पक्षं निन्दित्वा अनन्तं किंचित् वक्तुकामेन जयवलिना आकाशः परिगृहीत और तम च आकाशम उद्गीते नाम उद्गीत विद्यायां संपाद्य उपसंहरति अयम आकाशः उद्गीत विद्यायाः अन्ते तस्य उपसंहारपि श्रूयते कथं स एष परोवर्यान् उद्गीतः स एषः यः आकाशः वर्तते सः परोवर्यान् उद्गीतः वर्तते स एषः अनन्तः इति तच्च आनन्त्यं ब्रह्मलिङ्गम् अस्ति अनन्तरम् एषः आकाशः अनन्तः वर्तते अतः आनन्त्यं ब्रह्मलिङ्गम् अस्ति इदानीं पूर्वपक्षिणा एतदुक्तमासीत् किं कि आकाशशब्दस्य श्रवणेन सर्वादौ अस्माकं बुद्धौ भूताकाशस्य उपस्थितिः भवति कस्य समाधानं क्रियते
यत् पुनरुक्तं भूताकाशं प्रसिद्धिबलेन प्रथमतरं प्रतीयते इति अत्र ब्रूमः कि प्रथमतरं प्रतीतमपि सत् वाक्यशेषगतान् ब्रह्मगुणान् दृष्ट्वा न परिगणीयते। यद्यपि भूताकाशस्य उपस्थितिः बुद्धो सर्वादौ भवति, तथापि अत्र वाक्यशेषगतान् गतान् यान् ब्रह्मगुणान् दृष्ट्वा प्रथमस्य उपस्थितस्यापि भूताकाशस्य ग्रहणमत्र न क्रियते, न परिगृह्यते। अपि च अस्माभिः दर्शितश्च ब्रह्मणीपि आकाशशब्दः दर्शित एव अस्ति, है ना। आकाशो वै नाम नामरूपयोर्निर्भयिता इत्यादौ, तथा आकाशपर्यायवाची नामपि ब्रह्मणि प्रयोगो वर्तते। आकाश से पर्यायवाचिनः ये शब्दाः वर्तन्ते तेषामपि ब्रह्मणि प्रयोगः वर्तते, है ना। यथा ऋचो अक्षरे परमे व्योमन्, है ना, सप्तम्यन्तं पदम् अक्षरे परमे व्योमन्, व्योमन् इति तत्र सप्तमी एकवचनं करणीयं भवति, है ना। यहाँ प्रथमा एक वचन में ऐसा प्रयोग है, लेकिन इसका अर्थ जब करते हैं तो सप्तमी में करते हैं, व्योमनी ऐसा अर्थ करते हैं। अतः अक्षरे परमे व्योमनी अस्मिन् देवा अधि विश्वे निषेधु इति ऋक्संहितायाम् अस्ति। तो व्योम शब्द आकाशवाचकः, सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता, तत्रापि परमे व्योम्नि इति वक्तव्यमासीत्, किन्तु व्योमन् इति आर्षप्रयोगः, प्रतिष्ठिता। अनन्तरम् अथ व्योम आकाशस्य वाचकः। ओम कम ब्रह्म खम शब्दः आकाशस्य वाचकः, श्रीखं ब्रह्म आकाश, खं पुराणम् इति चैवमादौ। अतः वाक्योपक्रमेपि वर्तमानस्य आकाशशब्दस्य वाक्यशेषवशाद् युक्ता ब्रह्मविषयत्व अवधारणा, है ना। कथं तदुच्यते वाक्यशेषवशात्। अग्निः अधीते अनुवातम्, अग्निः अधीते, अग्निः अध्ययनं करोति। तर्हि अग्निः इत्युक्ते अत्र एषः भूताग्निः अथवा कश्चित् मानवकः। तर्हि वाक्यशेषः कः वर्तते? अनुवाकं, वेदम्। अग्निः वेदम् अधीते, तर्हि तस्य भूताग्निः वेदम् अधीते इति अर्थः तु न भवति। इत्युक्ते अग्निसदृशः कश्चित् तैजसः मानवकः वेदानाम् अध्ययनं करोति इति अर्थः अस्ति। तर्हि इति हि वाक्योपक्रमगतोपि अग्निशब्दः मानवकविषयो दृश्यते, तस्माद् आकाशशब्दं ब्रह्मेति सिद्धम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालय नमामि भगवत्पादं शङ्करं लोकशङ्करं, शङ्कराचार्यं केशवं बादरायणं, सूत्रभाष्यकृतो वन्दे अद्वैतम्। अहो।